कर्म करिष्यामि भगवाननुमन्यताम् ॐ भवावों महाविष्णोराग्नेया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूधर साक्षात्कार वैभवोत्सवाख्यञ्च कर्मणि तृतीयेहनि प्रातःकाले विशेष स्नपनाख्यञ्च कर्मणि शुद्धरत्सरत्सपरिपूर्णदेशो सर्वा देवतापो ऊर्ध्वस्वरापवोऽस्मिन् कुम्भे ओं वेदशतं वर्णये सहस्रं यज्ञयापाशावदापुरत्र तेभ्यो नेन्द्रस्य वितस्माद्यामहे त्वा विश्वेषदात्वमहितोऽनुसन्दो वैराजन्ते सूतनिदत्ता ओं विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि शाम्यन्तगीतयः अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे इदं विष्णुर्विचक्रमे त्रेधानिदेवतम् त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः धर्माणि धारयन् विष्णोः कर्माणि पश्यतो व्रतानि पश्यसे भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनीलासमेतस्य कल्याणवेङ्कटेश्वरस्वामिनः प्रीत्यर्थम् लोक कल्याणार्थं वैखानस भगवच्छास्त्रोक्तमार्गेण भोहज्जमया पूर्वोक्ते मंगलविशेषविशिष्टायां नस्यां भगवतस्य देवदेवस्य भगवतो नारायणस्य साधु जन प्रार्थना साधकीकरणे चरण वैभवोद्भासदारेण पावमान्य परन्तमां राजापत्यं पवित्रं यदोऽद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्य नीति समेतस्य कल्याण वेंकटेश्वर स्वामिना साक्षात्कार वैभवोत्सवाख्यंजि प्रातःकाले विशेष स्नपनाख्यंच कर्मणि स्नपन द्रव्य आराधनं च करिष्ये शुचिवो हव्यामृत शुचि नागं श्रींहिनोम्यद्धरगमुजुभ्यः रतेन सत्यमृतसापायन्ति जन्मानसुते पावका मधुनि ऋग्वेदमावाहयामि समर्पयामि आचमनीयं समर्पयामि ताम्बूलान् सर्वोपचारान् समर्पयामि सहस्रपाद सभूमिं विश्वतो तस्मात् जाता अजावयः यत्पुरुषं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षु मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत अन्तरिक्षं शीर्ष्णोऽद्यौ समवर्तत विश्वतः परमं नित्यं विश्वन्नारायणगोहरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति क्षीयन्ति भुवनानि विश्वा परोमात्रया भेदे विद्मरजसि पृथिव्या विष्णो देवत्व विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य क्षीरयोजना समुदरा तां पद्मिनीं शरणमहं प्रपद्मश्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे लक्ष्मी प्रचोदयात् ॐ महादेवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्विद्महे सर्वसिद्ध्यै धीमहि तन्नो प्रचोदयात्
पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठते पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्राः शरद्धविः सप्तासाधन्वरिधयः त्रिसप्तसमिधः कृताः देवायज्ञं दन्वानाः अनन्तरायाय सर्वस्तोमो सर्वस्य सिद्ध्यै सर्वमेव तेनाप्नोति सर्वं जयति